तां पद्मिनीगुं शरणमहं प्रपद्ये लक्ष्मीर्नेन नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवः सककीर्तिश्च मणिना सह प्रातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अबोधिम् असमृद्धिं च सर्वार्निन्नुत मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरेगं सर्वभूतानां त्वामिह बह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहे पशूनागं रूपमन्यस्य मये श्रीश्रेयतां यशः कर्धमेन प्रजाभूता मयि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीतवच मे गृहे निच देवीं मातरं श्रियं वासय मे कुले मातरं पद्ममालिनीं यशुचिप्रयतो भूत्वा जुह्यादाद्यमन्वहं श्रियः पञ्चदशच्चञ्च श्रीकामाः सततं जपेत् आनन्दगर्धमश्चैव चिक्लीत इति विश्रुतः ऋषयस्ते त्रया पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्मवुरु पद्माक्षी पद्मसंभवे त्वं माम्बा जस्वा पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनं मे द्युषतां देवीं सर्वकामार्थसिद्धयेत् पुत्रपौत्रधनं धान्यं हस्तश्वाज्जाविगोरधं भवसि माताम् आयुष्मन्तं करोतु मां